पितावानस्य महिमातो जायाय च पुरुषपादो विश्वभूतानि त्रिपादोषपुरुषपादो देहाभवात् पुनः ततो विश्वव्यक्ताः मर्दाकलाक्षणैरपि ततो विराट्याय जातु जातु अन्यविचितः पश्चात् भूमिमतो पुनः तस्मादज्ञात सर्वहुता नमः। ऐसे छूटेगा नहीं, वापस से छोड़ो। निद्मासनं मया दीयते तवोपदेशान मनीषोऽस्यन्तर्गते पिण्डितानिद्मासनं मया दीयते तवोपदेशितामः। एक और बार षोडशी अंतर्गते मनीषोऽस्ति साध्य अंतर्गते पिण्डोपरि प्रत्यवनेनि ते मया दीयते तवोपदेशान होमनादिनिदेव शिक्षते छोड़ो होमनादिनिदेव। ओम नमस्ते रुद्रमणि विभूतोति नमः बाहुभ्यामुत्ते नमो नमः सुकान्ते रक्तान्ते विष्णुकान्ते वसुन्धरे शेषाधार चतुरस्मापदे पदे उदाताति वराहे गोमयवस्ते गोमूत्रे पापनाशे गायसारं सर्वं काव्यां पापामे हंगामुखे सहस्रशीर्षा दुर्गा सहस्राक्ष सहस्राक्ष भूमिः सर्वतीर्थत्वाद आत्मतीर्थदशाकुलम्बः। ओम ओमायं गुरुप्रश्नीलक्रमे तथा पुरपित्रं च ब्रह्मकां सुरेन्द्रं यतेन कीर्तादीं सल्लेपं महापातं नाशनं महादानौषधिमलिकां जीवनं परमं स्मृतं ते निस्नानदेवेश ते निस्नानदेवेश मम पापं व्यापोहतु। ओम ओम ब्रह्मा त्रकतां विष्णु त्रकतां रुद्राचार्य वेदात्रकतां देवात्रकतां पुराणाचार्य त्रकतां गन्धर्वाचार्य त्रकतां मित्राचार्य त्रकतां सर्वत्र सावात्रकतां सर्वभ्यो देवभ्यो तृप्यताम सूर्यदेव आत्मग्रहे पितामह तृप्यन्ताम है। तीन बार पर दादा के नाम का थे, यदि नाम ध्यान है तो नाम ले लो, अथवा कहो कि आज उनके नाम का भी मैं तर्पण करता हूँ अपने परदादा के नाम का भी, यदि नाम नहीं ध्यान है तो। ओम आत्मतत्रा पितामह महानाम संबंधिनो तृप्यताम इदं सहस्रं जलं तस्मै सदा नमो नमः। तस्मै ओम अन्ये त्यादि अनुगोत्रस्य अनुनाम्ने तस्य एकादशे पंचकार नाम्ने पिण्डो दोनों पे दोनों बात दोनों पे पिण्डो उपरि एकादश विष्णु सात पंच सात नाम्ने पिण्डो उपरि प्रत्यव निमित्त मया तमोपदेशामः। ओम अनाथ चक्र गदाधर दो बात ओम अनाथ ओम अनाथ ओम अनादिनो देव शंकर चक्र गदाधर अक्षय कुंडलीवास प्रेतमस्ति प्रदोपवेदो संकाटं वेदवासा समुच्यतं ये नमस्यन्ति गोविन्दं न तेषां विद्यते वयं कृष्ण कृष्ण कृपालोत्व मगतिनां संसाराणां प्रतिपुरुषोत्तमो नारायण श्रेष्ठ लक्ष्मीकान्तजनार्दने अनेन तर्पणेनाथ सहस्रपाशापुरुषः सर्वतीर्थत्वा आद्यतीर्थदशाङ्गुलं पुरुषे वेदगुं सर्वं यद्भूतं यच्च भाव्यमुतामृतस्य यदन्नेनातिरोहति एतावानस्य महिमातो जाया यश्च पुरुषपादोऽस्य विश्वभूतानि त्रिपादस्यामृतं त्रिपादुकमुदे सूर्यपादोः देहा भवात् पुनः ततो विश्वं व्यक्रामशासनार्जनेयमि ततो विरार्याय ओम शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्। विश्वाधारं सत्यमेवनस्वाम्यं लक्ष्मीकान्तं कमलनयनं योगिविद्यानिगम्यं वन्दे विष्णुं भवयहरं सर्वलोकैकनाथम्। ॐ सुस्नाति सर्वतीर्थेषु सर्वयज्ञेषु शालाग्रामशिलासूर्यैर्मादिनं ये समाचरेत् गङ्गा गङ्गेति शोचाय कुर्यातस्य प्रणश्यन्ति कुर्यातस्य प्रणश्यन्ति पापानि कुत एव ते। इस पंचामृत पंचगव्य का पान कर लीजिए। ओम यतः पापं ते तिष्ठति मां ते प्रतिनाद पंचमस्य ओम नागत्यागत्यागत्यामि नमो नमः। पश्चिमे ओम कालिन्द्यागत्य कालिन्द्र कालिन्द्य स्थापयामि नमो नमः। वायुवे निवेशना महेरणाय महेरणाय है सत्यते योग ओम ओम तीर्घम यम गम लंबम ओम ब्रह्मणे नमः। आव्यामि स्थापयामि च ध्यायामि नमः भी बोला करो आगे ने। ओम इदं विष्णुवे चक्रमेते दानिद्ये पदं स मूर्मस्य पागुंसुरे नमो नमः। आव्यामि स्थापयामि च ध्यायामि। ओम नमस्ते रुद्रमणि बाहुभ्यामुक्ते नमो नमः। ओम रुद्रवे नमः। आव्यामि स्थापयामि च ध्यायामि। ओम यमाय स्वांगिरवस्ते पितृमते स्वाहा धर्माय स्वाहा धर्म पितरे ओम यमाय नमः। आव्यामि स्थापयामि च ध्यायामि। आपके पिताजी का ध्यान करो। ओम प्रेता चैता नरिद्रो वशर्मि यच्छतोः ग्रावसन्तु भवो नाथ शयता सतः। ओम तत्पुरुषाय नमः। आव्यामि स्थापयामि च ध्यायामि। सर्वे ततो नमस्कारं करोमि। कृतं यद् ब्रह्मादि पंचमूर्तीनां पूजनं ते ब्रह्मादये प्रियतामः। ओम वितर्ते पुंडरीकाक्ष नमस्ते विश्वभावनः नमस्तुभ्यं ऋषिकेश महापुरुष पूर्वज। ओम अनादिनिधनो देव शंख चक्र गदाधरे अक्षय पुंडरीकाक्षं प्रेत मुक्ति प्रदो भवे। पवित्रा पूर्णराज्य शीघ्रं मेघाग्रासं गावस्तु लोके मातरा दोषानोषां शबलो वेवतो कुलो भवताभ्यामनं सातामेतावसुतको। ओम नमो स्तनन्ताय सहस्रमूर्तये सहस्रपादाय शिरोरुवावे सहस्रनामे पुरुषाय सहस्रपते सहस्रकोटि युगधारिणे नमः नमः कमलनाभायं नमस्ते जगत्सारिणे नमस्ते नमस्ते केशवानन्दं वासुदेव नमोऽस्ते। देवेभ्य पुनः सप्तं धमानि सप्त च है। ओम शीर्षते लक्ष्मी च पत्न्या बहुरात्रि। नारियल पे करो, नारियल पे। ओम शीर्षते लक्ष्मी च पत्न्या नारियल रख दो। नक्षत्राणि लोकम वैभान है। ओम यद्येष देवेश सत्यरूप सनातने अनेन अर्घ्यप्रदानेन सर्वपापात् विमोचे सत्येश नमस्तुभ्यं पापाः परमेश्वर मया दत्ता अर्घ्यदानेन आत्मगुणः भदो भवे। ओम युञ्जन्ते मनौ तयुञ्जन्ते धियो विप्रा विप्र च द्वयतो विपच्चित विहोत्रा तदेवायुन विद्वैन्मय देवस्य सवितो परशुते स्वाहा। ऐरावती धेनुमती मोत्सुं सूर्यवती मनवेदस्याः वैष्णवन्नाः रोदसीः विश्वेते दादस्य पृथ्वीमपि मयुके स्वाहा। स्वाहा।